पूजेशे तदंगम मधुवर्कशुद्ध्यर्थम स्थलशुद्ध्यर्थम पात्रशुद्ध्यर्थम द्रव्यशुद्ध्यर्थम देवै ब्राह्मणे सह स्वस्ति पुण्याः शुद्धि पुण्याः वाचनं करिष्ये वाच्यता पुण्याः पंच पुण्याः पुण्यां वाचेष्ये वाच्यता ओम धारा सुदप्त सुजामानसे शुभाशुभतमा पूता पूततमा पुण्या पुण्यतमा मेद्या मेद्यतमा मृता मृतरसाः पूता ब्रह्मपुत्रेण पूता सूर्यस्य रश्मिभिः मम्मे जगन्देवने चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु अस्मिन् कुम्भे गंगा निधर्मते वारिपूर्णमावाहयामि अपां प्रतिमावाहयामि वर्णमावाहयामि वर्णः देवताभ्यो नमः आवाहयामि आदनात्यक्षतां समर्पयामि पाद्योः पाद्यं समर्पयामि हस्तियोगार्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं समर्पयामि स्नानाङ्गवाचमनीयं समर्पयामि आवाहयामि देवताभ्यो नमः हरिद्राचूर्णं समर्पयामि कुंकुमचूर्णं समर्पयामि सुवर्णपुष्पमन्त्रपुष्पाणि समर्पयामि वस्त्राभरणार्थे अक्षतां समर्पयामि नानाविधपरिमलधूपमाग्रापयामि देवताभ्यो नमः नानाविधपरिमलधूपमाग्रापयामि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्त्वाधीतयः शुभानि वर्धन्त वर्धतागाः शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्त्वाधीतयः शुभानि वर्धन्त वर्धतागाः शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्त्वाधीतयः शुभानि वर्धन्त वर्धतागाः शुभानि ओम अतोगाः देवागवन्तुनाथा विष्णुविचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुविचक्रमे त्रेधानिदधे पदं समूढमस्य भागं सुरे त्रीणिपदा विचक्रमे विष्णुर्गोपतागाभ्यः ततो धर्माणि धारयन्ने कर्माणि पश्यतागा व्रतानि पश्वशे इन्द्रस्य युद्धस्तगागा तद्दृष्टागा परमं पदं सदा पश्यन्ति सूरयः दिवीव चक्षुराततं तद्धिप्रासो विपन्यमो जागृवागं सस्यमिन्दते विष्णोर्यत्परमं पादं द्रवणोदाद्रवणसस्रस्य द्रवणोदासनस्य प्रियं तते द्रवणोदाभिरग्रेगे भागं देवेभ्यो विदधात्यायन्ने प्रचण्डमागाः स्थिरति दीर्घमायुः श्री जातुष्यगादिज्ञाय चुम्बयोगाजनितृभ्यो ददातु श्रियं मसानागामृतत्वामायन् भवति तस्य समिधामितद्योने यागं गौर्यासिनी वालियाराकाय सरस्वती इन्द्राणि मक्वहोतेगे वर्णानीं स्वस्तेगे यस्यावृद्धा कीर्णा मणिमाना मर्त्यमर्त्यो जो हवीमि जातवेदोषो अस्मातु देहि प्रजाभिरग्ने अमृतत्वमस्यां यस्वैतुं सुपदे जातवेदोलोकमग्ने गुणमस्योनम् अश्विनगं सुपुत्रणं वीरवन्तं गोवन्तप्रेमजते स्वस्ति नरे प्रजां मे गोपाय अमृतत्वाज्जीवसेगे जातां जनश्यमाणां च अमृते सत्ये प्रतिष्ठिता सर्वे देवागाः प्रियन्ता सर्वे ग्रह प्रियन्ता सर्वे पितरः प्रियन्ता सर्वविधपत्न्याः प्रियन्ता सर्वशय प्रियन्ता सर्वशिवपत्न्याः प्रियन्ता सर्ववेदा प्रियन्ता सर्वे